ओम श्री गुरुभ्यो नमः। శ్రీమద్భగవద్గీత 14వ అధ్యాయం గుణత్రయ విభాగ యోగం 21వ శ్లోకము. అర్జున ఉవాచ కైర్లింగైస్త్రీన్ గుణానేతానతీతో భవతి ప్రభో కిమాచారః కథం చైతాన్ స్త్రీన్ గుణానతివర్తతే. అర్జునుడు ఇలా అడిగెను, ఓ ప్రభు, ప్రకృతి త్రిగుణములకు అతీతముగా అయిన వారి లక్షణములు ఏ విధముగా ఉంటాయి? వారు ఏ విధముగా ప్రవర్తిస్తారు? మానవుడు త్రిగుణాతీతుడు అగుటకు ఉపాయమేమి? అర్జున ఉవాచ కైర్లింగైః త్రీన్ గుణానేతాన్ కైర్లింగైస్త్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో అతీతో భవతి ప్రభో కైర్లింగైస్త్రీన్ గుణానేతానతీతో భవతి ప్రభో కిమాచారః కథం చైతాన్ కిమాచారః కథం చైతాన్ త్రీన్ గుణానతివర్తతే కిమాచారః కథం చైతాన్ స్త్రీన్ గుణానతివర్తతే అర్జున ఉవాచ కైర్లింగైః త్రీన్ గుణానేతాన్ కైర్లింగైస్త్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో అతీతో భవతి ప్రభో కైర్లింగైస్త్రీన్ గుణానేతానతీతో భవతి ప్రభో కిమాచారః కథం చైతాన్ కిమాచారః కథం చైతాన్ త్రీన్ గుణానతివర్తతే కిమాచారః కథం చైతాన్ స్త్రీన్ గుణానతివర్తతే అర్జున ఉవాచ
कैर्लिङ्गैः स्त्रीन् गुणानेतान् कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो अतीतो भवति प्रभो किमाचारः कथं चैतान् किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते त्रीन् गुणानतिवर्तते अर्जुन उवाच अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो अतीतो भवति प्रभो किमाचारः कथं चैतान् किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते त्रीन् गुणानतिवर्तते अर्जुन उवाच अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते अर्जुन उवाच अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते अर्जुन उवाच अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते अर्जुन उवाच अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् त्रीन् गुणानतिवर्तते अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतान् अतीतो भवति प्रभो किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते
किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। अर्जुन उवाच कैर्लिङ्गैः स्त्रीन् गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चैतान् स्त्रीन् गुणानतिवर्तते। सर्वं श्रीकृष्णार्पणमस्तु।